श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गणनां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पतिं शृण्वन्नोतिभिः सेदसादनं प्रणो देवी सरस्वती वाचेभिर्वाचिनीपति धीनामभित्रयवतो गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ सहस्रशीर्षा पुरुषः सहस्राच्च सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुषये वेदकं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येषानः यदन्नेनाधिरोहति एतावाणस्य महिमा अथोऽध्यायागश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्तौ दहीत् पुरुषः पादोऽस्य येहाद्भवात् पुनः ततो विश्वं व्यक्रामद शासनानशने अभि अस्मात् विराड जायत विराजो अधिपूरुषः स जातो अत्यरिच्छथ पश्चात् भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वतः वसन्तोऽस्यासीदाज्यम् ग्रीष्मयुग्मः शरद्धभिः सप्तास्यासन् परितयः त्रिसप्तक्समिदकृताः देवायत्यघ्यन्दन्वानाः अभत्नन् पुरुषं पशुं तं यज्ञं बर्हिषे प्रौक्षन् पुरुषं जातमकृतः तेन देवा अयुजन्त साध्या ऋषयश्च ये तस्मादज्ञात् सर्वौदः संवृतं बृहदाध्यं पशोगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश्च ये तस्मादज्ञात् सर्वौदः वृषः सामानि जग्झुरे छन्दागुंसि जग्धुरे तस्माद् यजुस्तस्मानजायत तस्मादश्वा अजायन्त एकेशोभयाजतः गावोह जग्धुरे तस्माद्जाता अजावयः यत्पुरुषं व्यततुः कथिता व्यकल्पयन् एताहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विबधनि यदास्ते दाता पुरस्ताद्बुधा जहार सक्र-प्रविद्वान् प्रतिसत्ततस्रदः तमेवं विद्वान्नमृतः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सृजन्ते यत्र पूर्वे साध्या सन्ति देवाः। ॐ नमो नारायणाय। ॐ नभ्यः सम्भूत पृथिव्यैरस आच्छ विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विदधद्रूपवेदे तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान्नमृत इह भवति नान्यः पन्था विद्यते नाय प्रजापतिश्चर्तिगर्भेऽन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः दपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मय रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनिषाणाम् अमुं मनिषाणाम् सर्वं मनिषाणाम् तच्छय्योरावृणीमहे गातुं जिघ्याय गातुं जिघ्यपते दैवीः स्वस्तिरस्तुनः
स्वस्तिर्मानुषेभ्यः ऊर्ध्वं दिगातु बेढ्यं तन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्तिः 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 ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वपदीपदे पदिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरोऽध्यात्मध्यानं नारायणः परः यश्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेन्तं विश्वशम्भुवं पद्मघोषप्रदेघाशुकं हृदयं चाप्यतोमकम् अधोनिष्ठापदस्थान्तेनाभ्यामुपरितिष्ठते ज्वालमालाकुलं भाति विश्वस्याहितनं महत् सन्ततकं शिलाभिस्थुलं भक्त्याघोषसन्निभं तस्यान्ते सुशिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्तिर्विश्वतोमुखः सोऽघ्रभग्वजन् तिष्ठन्नाहारमधिरः कविः तिर्यघोर्दुमदस्याहीरस्मयस्तस्य सन्तता सन्थापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयो ओर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे भवाश्वरः नीवारशूकवत्तन्वे भीताभा आस्वत्यणूपमा तस्या आशिखाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्मस्य शिव स हरिसेन्द्रश्रोक्चरः परमेश्वरान् हृदगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 स्वस्ति प्रजाभ्यां परिपालयन्त्यां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम् मातङ्गवदन आनन्द सदन मातङ्गवदन आनन्द सदन मातङ्गवदन आनन्द सदन मातङ्गवदन आनन्द सदन महादेव शिव शम्भो नन्दन महादेव शिव शम्भो नन्दन आतङ्गवदन आनन्द सदन आतङ्गवदन आनन्द सदन आय विनाशक मूषिकवाहन आय विनाशक मूषिकवाहन माता महेश्वरी भवानी नन्दन माता महेश्वरी भवानी नन्दन महागणपते मङ्गलचरण महागणपते मङ्गलचरण
दुर्गे देवी दुर्गति नाशिनी दुर्गे दुर्गे देवी दुर्गति नाशिनी काली काली महाकाली कपालिनी दुर्गे दुर्गे देवी दुर्गति नाशिनी भगवती भारती देवी सरस्वती भगवती भारती देवी सरस्वती भवानी लक्ष्मी नारायणी भवानी लक्ष्मी नारायणी निवासिनी साई जननी जगति निवासिनी साई जननी दुर्गे दुर्गे देवी दुर्गति नाशिनी काली काली महाकाली कपालिनी दुर्गे देवी दुर्गति नाशिनी भगवती भारती देवी सरस्वती भवानी लक्ष्मी नारायणी निवासिनी साई जननी जगति निवासिनी साई जननी दुर्गे दुर्गे देवी दुर्गति नाशिनी संगसाई चंद्रशेखरा भूषि संगसाई चंद्रशेखरा Shangara
भजो रघुरामं भजो रामं भजो रघुरामं भजो रघुकुलतिलकं रामं भजो जय हो साई राम जय हो साई राम
भक्ति पूरी कररा
समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।